भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषुः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या जातवत जानो रुद्रमृडजा याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमजा गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु पाहि पुंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविज्जगदजक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुणभुत बभ्रुः सुमङ्गलः ये देवागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैकागुम् हेड ईमहे असंयो वसर्पति नीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्मुदहार्यः उतैनम् विश्वाभूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अथोजे अस्य सत्त्वानो हन्तेभ्यो कदम् नमः प्रमुञ्च धन्वनस्त्वमुभजोरार्तियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो मप अवसत्य धनुत्वगुम् सहस्राक्षशतेषु धे निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तजास्मान् विश्वतस्त्वमजक्ष्मजा परिभुजा नमस्ते अस्त्वाजुधाजानातताज धृष्णवे उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेति तस्मान् वृणक्तु विश्वतः अथोज इषुधिस्तवारे अस्मन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपभीतिने पुष्टानाम् पतये नमो
नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राजातताविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याजपदानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनाम् पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाग निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः श्रिता विद्धो जिघागुम् दद्धो मुष्टताम् पतये नमो नमोऽसि बद्धो नक्तञ्चरद्धः प्रकृन्तानाम् पतये नमो नम उष्णीषिणे गिरिचराजकुलुञ्चानाम् पतये नमो नम इषुबद्धो धन्वादिभ्यश्च वो नमो नम आदन्